सर्वभूतानां ब्रह्माधिपतिर्महिर्ब्रह्मणोऽह पतिर्ब्रह्मा शिवो नैवस्तु सदाशिवो शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्महिर्ब्रह्मणोऽह पतिर्ब्रह्मा शिवो नैवस्तु सदाशिवो शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्महिर्ब्रह्मणोऽह पतिर्ब्रह्मा शिवो नैवस्तु सदाशिवो शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च